नमो नमः। नमः सर्वेभ्यः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वतीपरमेश्वरौ। मित्राणि, अद्य वयं प्रश्नोत्तरीं पश्यामः। साहित्यदर्पणस्य षष्ठपरिच्छेदे ये अंशाः प्रमुखाः वर्तन्ते, परीक्षा उपयोगिनः वर्तन्ते, तानेव अंशान् अधिकृत्य केचन प्रश्नाः निर्मिताः आसन्। एका परीक्षा अपि समायोजिता आसीत्। तस्यां परीक्षायां प्रायः 200 छात्राः भागम् अगृह्णन्। अधुना वयं तस्य प्रश्नपत्रस्य समाधानं कुर्मः। तर्हि पश्यतु, अत्र प्रथमं प्रश्नं नाम प्रथमः यः प्रश्नः अस्ति, प्रासङ्गिकं प्रदेशस्थं चरितं किमुच्यते? तत्र विकल्पाः सन्ति पताका, प्रकरी, बीजं, कार्यं। तर्हि प्रासङ्गिकं प्रदेशस्थं, प्रासङ्गिकम् इति वृत्तम् अस्ति, पुनः प्रदेशस्थं झटित्येव आरभ्य पुनः समाप्यते, बहुकालपर्यन्तं न गच्छति। तर्हि तत्र किं भवति? प्रकरी इति भवति। एतस्य उत्तरं प्रकरी। तदनन्तरं द्वितीयः प्रश्नः, कति अर्थोपक्षेपकाः सन्ति? 3, 7, 5, 10। तर्हि एतस्य उत्तरं 5 अर्थोपक्षेपकाः। तदनु नाटके अङ्गीरसः वर्तते वीरः, हास्यः, शान्तः, अद्भुतः इति। तर्हि एतस्य उत्तरं भविष्यति वीरः। अत्र नाटके अङ्गिरसः यः अस्ति सः वीरः एव भवति। शृङ्गारः वीर एव वा इति रसद्वयस्य ग्रहणं कृतं साहित्यदर्पणकारेण। तदनु प्रस्तावना न विद्यते, प्रस्तावनायाः भेदः नास्ति, न विद्यते इति लिखितं। पश्यतु, एतादृशः प्रश्नः अपि परीक्षायाम् आगच्छति। प्रस्तावनायाः भेदः नास्ति कः? अत्र विकल्पेषु अवलगितं, प्रयोगातिशयः, उद्घात्यकः, प्रवेशकः इत्यस्ति। तर्हि प्रस्तावना नास्ति, प्रस्तावना न विद्यते इति एतस्य उत्तरं भविष्यति प्रवेशकः। तदनन्तरं पारिपार्श्विकः कस्यानुचरः वर्तते? कस्य अनुचरः अस्ति पारिपार्श्विकः? तत्र प्रस्तावनायां सूत्रधारेण सहिताः नटी, विदूषकः पारिपार्श्विकः एव वा इति उच्यते। तर्हि तत्र पारिपार्श्विकः कः? कस्य अनुचरः? सूत्रधारस्य, नायकस्य, स्थापकस्य, विदूषकस्य। तर्हि एतस्य उत्तरं भविष्यति स्थापकस्य इति। सः सूत्रधारसदृशगुणाकारः स्थापकः वर्तते। तदनु प्रश्नः अस्ति दिव्यादिव्यनायकः। अत्र दिव्यादिव्यः इति भवेत्, दिव्यः इति टङ्कणदोषः अस्ति। दिव्यादिव्यः कः? अत्र विकल्पेषु श्रीकृष्णः, दुष्यन्तः, श्रीरामः, अर्जुनः। तर्हि श्रीकृष्णः तु दिव्यः, दुष्यन्तः तु राजर्षि, अर्जुनस्य गणना न कृता। तर्हि एतस्य सम्यक् उत्तरं भविष्यति श्रीरामः। सः दिव्यः अपि नराभिमानी, अदिव्यः अपि। तदनु माङ्गल्यशङ्खचन्द्राब्जकोककैरवसंसिनी का अस्ति? नान्दी, प्रकरी, पताका, चूलिका। तर्हि एतस्य उत्तरं नान्दी। तत्र मङ्गलवाचकशब्दानां प्रयोगः भवति, शङ्खस्य प्रयोगः भवति। चन्द्र, अब्ज, अब्ज नाम कोमलं, कोक नाम चक्रवाकः, कैरव इत्यादि नदीनाम् अपि तत्र प्रयोगः भवति, कुमुद, कैरव। तदनन्तरं यदि प्रयोगे एकस्मिन् प्रयोगन्यः प्रयुज्यते तेन पात्रप्रवेशश्चेत्। पश्यतु, पात्रप्रवेशः कुत्र भवति? तर्हि अत्र प्रयोगे एकस्मिन् प्रयोगे अन्यः प्रयोगः यदि प्रयुज्यते तर्हि तत्र किं भवति? तथोद्धातः, प्रवर्तकम्, अवलगितं, प्रयोगातिशयः। तर्हि तत्र प्रयोगातिशयः एव सम्यक् उत्तरं भवति। तदनु अन्तर्जवनिकासंस्थैः सूचनार्थस्य का? तर्हि प्रवेशकः, विष्कम्भकः, पताका, चूलिका। एतस्य उत्तरं भवति चूलिका। जवनिका मध्ये अन्तः यदि जवनिकायां कश्चन स्थित्वा वाक्यं वदति
तर्हि तत्र चूलिका भवति। एतत् सर्वम् अर्थोपक्षेपकः वर्तते। तदनु भरतमुनेः मतानुसारं पूर्वरङ्गस्य कति अङ्गानि सन्ति? पूर्वरङ्गस्य प्रत्याहारादिकानि अङ्गानि भवन्ति खलु, तर्हि भरतमुनेः मतानुसारं कति अङ्गानि? 20 अङ्गानि सन्ति। तत्र शारदतनयमतानुसारेण 22 अङ्गानि भवन्ति। तदनु अभिनयः कतिविधः इति उच्यते। अभिनयः त्रिविधः, द्विविधः, पञ्चविधः, चतुर्विधः। एतस्य सम्यक् उत्तरं भवति चतुर्विधः। आङ्गिक, वाचिक, आहार्य, सात्विक इति चतुर्विधः अभिनयः अस्ति। अल्पमात्रं समुदिष्टं बहुधा यत् विसर्पति तत् किमुच्यते? पश्यतु, लघु अस्ति, पुनः बहु बृहत् रूपेण तस्य विस्तारः भवति एवं। तर्हि तत् किम्? विन्दुः, बीजं, कार्यं, तरुः। तर्हि एतस्य उत्तरं भवति बीजं। फलावाप्तौ व्यापारोति त्वरान्वितः कः? नियताप्तिः, आरम्भः, फलागमः, प्रयत्नः। पश्यतु, यत्र फलस्य प्राप्तिः आवश्यकी, व्यापारः अतित्वरान्वितः भवति, शीघ्रं शीघ्रं प्रयत्नः क्रियते। तर्हि एतस्य उत्तरं भवति प्रयत्नः। तदनु विश्वनाथमतेन काव्यं कतिविधं? काव्यं कतिविधं? बहुभिः काव्यं त्रिविधम् उत्तम मध्यम अधमत्वेन स्वीकृतं। परन्तु विश्वनाथस्य मतानुसारेण काव्यं कतिविधम् इति प्रश्नः अस्ति। द्विविधं, त्रिविधं, चतुर्विधं, पञ्चविधं। तर्हि एतस्य उत्तरं द्विविधं। तत्र दृश्यश्रव्यत्वभेदेन, पुनः तत्र ध्वनिकाव्यं, गुणीभूतव्यङ्ग्यकाव्यम् इति भेदद्वयं वर्तते। तदनु गर्भसन्धौ कार्यावस्था का? गर्भसन्धिमध्ये कार्यावस्था का भवति? पश्यतु, गर्भसन्धि तृतीयः सन्धिः अस्ति। कार्यावस्थायां तृतीया कार्यावस्था का? आरम्भः, प्रयत्नः, प्राप्त्यासा। पश्यतु, अत्र प्राप्त्यासा अस्ति, तर्हि उत्तरं भविष्यति प्राप्त्यासा। भारतीवृत्तेः अङ्गं नास्ति। प्ररोचना, प्रवर्तकं, वीथि, प्रहसनं। तर्हि भारतीवृत्तेः 4 अङ्गानि सन्ति। तत्र प्ररोचना, वीथि, प्रहसनम्, आमुखम् इति। परन्तु प्रवर्तकं नास्ति, अङ्गं नास्ति इति उक्तम्। एतादृशः प्रश्नः परीक्षायाम् आगच्छति, तत्र अनवधानं न भवेत्, अवधानता अपेक्षिता। अनवधानकारणेन प्रश्नस्य उत्तरम् अशुद्धं भविष्यति। अतः प्रवर्तकं, बहवः अङ्गं किमिति विचिन्त्य प्ररोचनायां नुदन्ति, तर्हि क्लेशः भवति, नेगेटिव् मार्किङ्ग् भवति। तदनन्तरम् अङ्कादौ प्रयुज्यते। अङ्कस्य आदौ कस्य प्रयोगः भवति? प्रवेशकः, विष्कम्भकः, चूलिका, अङ्कावतार। तर्हि अङ्कावतार तु अङ्कस्य अन्ते अस्ति, अथवा द्वयोः मध्ये। चूलिका तु जवनिका संस्थैः भवति। प्रवेशकः तु अङ्कद्वयास्यन्तः भवति। तर्हि अङ्कादौ कः? विष्कम्भकः भवति। यत्र स्याद् अङ्क एकस्मिन् अङ्कानां सूचनाखिला तत् किम्? अङ्कावतारः, प्रवेशकः, अङ्कमुखं, विष्कम्भकः। तर्हि एतस्य उत्तरं भवति अङ्कमुखं। व्यापी प्रासङ्गिकं वृत्तं किमुच्यते? व्यापी, पश्यतु, प्रथमः प्रश्नः आसीत् प्रासङ्गिकं प्रदेशस्थं चरितं किं भवति? प्रकरि। परन्तु व्यापी, यदि प्रासङ्गिकं वृत्तं बहुकालपर्यन्तं व्यापकं भवति, तर्हि तत् किं भवति? पताका। पश्यतु, विकल्पेषु पताका अस्ति न वा? पताका, कार्यं, बिन्दुः, प्रकरी। तर्हि एतस्य उत्तरं पताका। निर्वहणसन्धेः कति अङ्गानि सन्ति? 12, 15, 13, 14। निर्वहण नाम अन्तिमः सन्धिः। तर्हि निर्वहणसन्धेः 14 अङ्गानि सन्ति। तदनु अभिज्ञानशाकुन्तले नान्दी वर्तते। कीदृशी नान्दी अस्ति? नान्दी तु द्विधा साहित्यदर्पणकारेण स्वीकृता। 12 पदानान्दी, 8 पदानान्दी। तर्हि अभिज्ञानशाकुन्तले तत्र 8 मूर्तिविषये वर्णनास्ति। अभिज्ञानशाकुन्तले 8 पदानान्दी वर्तते। तदनु समुचितक्रमं चिनुत इति अस्ति। बीजं, पताका, प्रकरी, बिन्दुः, कार्यम्। एतस्य सम्यक् उत्तरं भवति बीजं, बिन्दुः, पताका, प्रकरी, कार्यम् इति चतुर्थः विकल्पः। तदनु यत्र मुख्यफलोपायः उद्भिन्नः गर्भतोऽधिकः तत्र कः सन्धिः? गर्भतः अधिकः। पश्यतु,
एतदेव द्रष्टव्यं गर्भतः अधिकः अस्ति चेत् गर्भात् परं कः सन्धिः विमर्शः तर्हि अत्र विमर्शसन्धिः भवति तदनु नाटके नायकः वर्तते नाटके कीदृशः नायकः भवति धीरोदात्तः धीरोधत्तः धीरललितः धीरप्रशान्तः धीरप्रशान्तः तु प्रकरणे भवति तर्हि धीरोदात्तः नाटके भवति यथा दुष्यन्तः वस्तु कतिधा विभज्यते नाटकीय वस्तु कतिधा विभज्यते त्रिधा पंचधा द्विधा चतुर्धा वस्तु द्विधा विभज्यते यथा प्रासंगिकम् आधिकारिकम् इति सूत्रधार सदृश गुणाकारः कः विदूषकः स्थापकः पारिपार्श्विकः न कोऽपि तर्हि एतस्य उत्तरं भवति स्थापकः रंगविघ्नोपशान्तये नाट्यवस्तुनः पूर्वं कुशीलवाः प्रकुर्वन्ति कम् आमुखं नान्दिं प्रस्तावनां पूर्वरंगम् इति उत्तरं भवति अनुदातोक्त्या नीचपात्रप्रयोजितः अङ्कद्वयान्तः विज्ञेयः नीचपात्रप्रयोजितः अङ्कद्वयस्य अन्तः विधीयते तर्हि विस्कम्भकः प्रवेशकः अङ्कावतारः अङ्कमुखं प्रवेशकः एव उत्तरं सम्यक् भवति यतोहि अत्र नीचपात्रप्रयोजितः अस्ति अनुदातोक्त्या इति उभयं पदं दृष्ट्वा वयं प्रवेशकं चिनुमः कति उपरूपकाणि सन्ति उपरूपकाणां संख्या का रूपकाणि तु 10 उपरूपकाणि कति 10 15 16 18 उत्तरं भवति 18 फलस्य प्रथमहेतुः कः फलस्य प्रथमहेतुः वर्तते प्रकरी बीजं पताका बिन्दुः पश्यतु वृक्षस्य प्रथमः हेतुः कः बीजं तर्हि फलस्यापि प्रथमः हेतुः बीजम् एव तर्हि एवम् अत्र 30 प्रश्नाः आसन् प्रत्येकमपि प्रश्नः परीक्षा उपयोगी वर्तते भवताम् अवधानं प्रत्येकमपि प्रश्ने भवेत् एतदनुगुणं भवतां सिद्धता अपि प्रचलेत् अस्तु मित्राणि तर्हि एवम् अस्माकं सिद्धता अपि भवेत् तर्हि पश्यामः अत्र सबमिट् कुर्मः कति अङ्काः आगच्छन्ति इति एवं भवन्तः स्वस्य अङ्कान् द्रष्टुं शक्नुवन्ति आम् तर्हि इदानीं परीक्षा समाप्ता अत्र 30 अङ्काः आगताः एतत् प्रश्नपत्रं तु मया एव निर्मितं भवतां कृते एव निर्मितमासीत् अतः भवतां सिद्धतानुगुणम् एते प्रश्नाः निर्मिताः यदि अत्र अङ्काः न्यूनाः सन्ति तर्हि भवन्तः स्वसिद्धताम् इतोपि अग्रे सारयन्तु भवतां सर्वेषां कृते हार्दाः शुभकामनाः वितीर्य विरमामि विस्तरात् जयतु भारतं जयतु संस्कृतं धन्यवादाः।